द्रोभ्यामशोभितलाङ्गलं सुलमुसलं कादम्बरी चञ्चल रत्नाढ्यो वरकुण्डलै भुजबलैराक्रान्तो भूमण्डलं वज्राभ्यमरचारुगण्डजुगलं वज्राभ्यमरचारुगण्डजुगलं नागेन्द्रोश्चन्द्रज्वलं सङ्ग्रामिश्चपलं ससङ्ख्यधबलं श्रीकामपालं भजे श्रीकामपालं भजे। भवद्भ्यः सर्वेभ्यः भगवतः श्री बलदेव जन्मोत्सवस्य हार्दाः अभिनन्दनानि शुभाशयाः।